ओम श्री सांब सदाशिवाय नमः। श्री गणेशाय नमः। शौनक उवाच हे सूत महाप्राज्ञ सर्वसिद्धान्तवित् प्रभो आख्याहि मे कथासारं पुराणानां विशेषतः। सदाचारश्च सद्भक्तिर्विवेको वर्धते कथं स्वविकारनिरासश्च सज्जनैः क्रियते कथं। सूत उवाच धन्यस्त्वं मुनिशार्दूल श्रवणप्रीतिलालसः अतो विचार्य सुधिया वच्मि शास्त्रं महोत्तमं। कालव्यालमहात्रास विध्वंसकरमुत्तमं शैवं पुराणं परमं शिवेनोक्तं पुरा मुने। जन्मान्तरे भवेत् पुण्यं महद्यस्य सुधीमतः तस्य प्रीतिर्भवेत् तत्र महाभाग्यवतो मुने। एतच्छिवपुराणं हि परमं शास्त्रमुत्तमं शिवरूपं क्षितौ ज्ञेयं सेवनीयं च सर्वथा। राजसूयेन यत्पुण्यमग्निष्टोमसतेन च तत्पुण्यं लभते शम्भोः कथाश्रवणमात्रतः। मुहूर्तं वा तदर्धं वा क्षणं च वा ये शृण्वन्ति पुराणं तन्न तेषां दुर्गतिर्भवेत्। एको जरामरः स्याद्वै पिबन्नेवामृतं पुमान् शम्भोः कथामृतं कुर्यात् कुलमेवा जरामरं। सदा सेव्या विशेषतः। एतच्छिवपुराणस्य कथा परमपावनी। एतच्छिवपुराणस्य कथा श्रवणमात्रतः किं ब्रवीमि फलं तस्य शिवश्चित्तं समाश्रयेत्। 24,000 ग्रन्थोऽयं सप्तसंहितः भक्तित्रिकसुसम्पूर्णः शृणुयात्तं परादरात्। एतच्छिवपुराणं हि सप्तसंहितमादरात् परिपूर्णं पठेद्यस्तु स जीवन्मुक्त उच्यते। किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः शैवं पुराणमेकं हि मुक्तिदानेन गर्जति। एतच्छिवपुराणस्य कथा भवति यद्गृहे तीर्थभूतं हि तद्गेहं वसतां पापनाशनं। गंगाद्याः पुण्यनद्यश्च सप्तपुर्यो गया तथा। एतच्छिवपुराणस्य समतां यान्ति न क्वचित्। चतुर्वर्गप्रदं शैवं पुराणममलं परं श्रोतव्यं सर्वदा प्रीत्या पठितव्यं विशेषतः। शैवं पुराणमिदमात्मविदां वरिष्ठं सेव्यं सदा परमवास्तु सता समर्च्यं। तापत्रयाभिशमनं सुखदं सदैव प्राणप्रियं विधिहरीशमुखामराणां। के विशुध्यन्त्यनया कथया पापिनः कलौ
वदतान् कृपया सूत कृतार्थं भुवनं कुरु। सूत उवाच ये मानवाः पापकृतो दुराचाररताः खलाः कामादिनिरता नित्यं तेऽपि शुध्यन्त्यनेन वै। पुराणस्यास्य पुण्यं सन् महापातकनाशनं भुक्तिमुक्तिप्रदं चैव शिवसन्तोषहेतुकम्। आसीत् किरातनगरे ब्राह्मणो ज्ञानदुर्बलः दरिद्रो रसविक्रेता वेदधर्मपराङ्मुखः सन्ध्यास्नानपरिभ्रष्टो वैश्यवृत्तिपरायणः देवराज इति ख्यातो विश्वस्तजनवञ्चकः। एकदैकतडागे स स्नातुं यातो महीसुरः वेश्यां शोभावतीं नाम दृष्ट्वा तत्रातिविह्वलः। एकदेर्ष्यावसाद्रात्रौ मातरं पितरं वधूं प्रसुप्तान्यवधीद्दुष्टो धनं तेषां तथा हरत्। कदाचिद्दैवयोगेन प्रतिष्ठानमुपागतः शिवालयं ददर्शासौ तत्र साधुजनावृतं। देवराजश्च मासान्ते ज्वरेणापीडितो मृतः बद्धो यमभटैः पाशैर्नीतो यमपुरं बलात्। धन्या शिवपुराणस्य कथा परमपावनी यस्याः श्रवणमात्रेण पापीयानपि मुक्तिभाक्। शौनक उवाच सूत सूत महाभाग सर्वज्ञोऽसि महामते त्वत्प्रसादात् कृतार्थोऽहं पुनः पुनः। समुद्रनिकटे देशे ग्रामो बाष्कलसंज्ञकः वसन्ति यत्र पापिष्ठा वेदधर्मोज्झिता जनाः। एवं कुजनसंवासे ग्रामे बाष्कलसंगिते तत्रैको बिन्दुगो नाम विप्र आसीन्महाधमः। एकदा दैवयोगेन सम्प्राप्ते पुण्यपर्वणि सा नारी बन्धुभिः सार्धं गोकर्णं क्षेत्रमाययौ। देवालयेऽथ कस्मिंश्चिद् दैवज्ञमुखतः शुभां शुश्रावसत्कथां शम्भोः पुण्यां पौराणिकीं च सा। कथा समाप्तौ सा नारी निर्गतेषु जनेषु च भीता रहसि तं प्राह शैवं संवाचकं द्विजं। पश्चात्तापः पापकृतां पापानां निष्कृतिः परा सर्वेषां वर्णितं सद्भिः सर्वपापविशोधनं। कथया सिद्ध्यति ध्यानमनया गिरिजापतेः ध्यानाज्ञानं परं तस्मात् कैवल्यं भवति ध्रुवं। स्नात्वा तीर्थजले नित्यं जटावल्कलधारिणी भस्मोद्धूलितसर्वाङ्गी रुद्राक्षकृतभूषणा। अथ तत्र समारूढा महेशानुचरैर्वरैः नीता शिवपुरीं सद्यो ध्वस्तसर्वमला च सा। सुसत्कृतो महेशेन पार्वत्या च स बिन्दुगः स्वगणश्च कृतः प्रीत्या सा भवद्गिरिजा सखी। दैवज्ञं च समाहूय
सन्तोष्य च जनान्वितः मुहूर्तं शोधयेच्छुद्धं निर्विघ्नेन समाप्तये। विवाहे यादृशं चित्तं तादृशं कार्यमेव हि अन्या चिन्ता विनिर्वार्या सर्वा शौनकलौकिकी। व्यासासनसमारूढो यदा पौराणिको द्विजः असमाप्तौ प्रसङ्गस्य नमस्कुर्यान्न कस्यचित्। व्यासरूपप्रबोधाग्र्य शिवशास्त्रविशारद एतत्कथाप्रकाशेन मदज्ञानं विनाशय। पुंसां दीक्षाविहीनानां नाधिकारः कथाश्रवे श्रोतुकामैरतो वक्तुर्दीक्षाग्राह्या च तैर्मुने। ते जन्मभाजः खलु जीवलोके ये वै सदा ध्यायन्ति विश्वनाथं। वाणी गुणान् स्तौति कथां शृणोति श्रोत्रद्वयं ते भवमुत्तरन्ति।